Recording in progress. ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अध त्रयस्त्रिंशत्तमोऽध्यायः। मैत्रेय उवाच एवं निशम्य कपिलस्य वचो जनित्री सा कर्दमस्य दयिता किल देवहूतिः विस्रस्तमोकपडला तमभिप्रणम्य तुष्टावतत्त्वविषयाङ्गिदसिद्धिभूमिम् देवहूतिरुवाच अधाप्यजोन्दः सलिलेशयानं भूतेन्द्रियार्थान् त्वमयं वपुस्ते गुणप्रवाहं सदशेषबीजं दध्यौ स्वयं जठरराब्जजातः स एव विश्वस्य भवान् विदत्ते गुणप्रवाहेण विभक्तवीर्यः सर्गाद्यनीको अभिदताभिः सन्धिः आत्मेश्वरो तर्क्यः सहस्रशक्तिः सत्वं भूतो मे जठरेण नाथ कथं नु यस्योदर एतदासीत् विश्वं युगान्ते वटपत्र एकः शेते स्म माया शिशुरग्निपानः त्वं देहतन्त्रप्रशमया पद्मनामां देनिशेषभाजां च विभो विभूतये यथावतारास्तव सूकरादय तथायमप्यात्मपदोपलब्धये यन्नामधेय श्रवणानुकीर्तना द्युल्प्रह्णान्वद्युल्स्मरणादपि क्वचित् स्वादोऽपि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नु दर्शनात् अहो भदश्वपचोतो शरीरान् यज्जिह्वाग्रे वर्तते नाम तुभ्यं ते पुस्तपस्ते जुहुवुः सनुकार्यया ब्रह्मानुचूर्णाम गृह्णन्ति ये ते तं त्वामकं ब्रह्म परं पुमांसं प्रत्यक्श्रोत्रस्यात्मनि संविभावयं स्वतेजसा द्वत्सगुणप्रवाहं वन्दे विष्णुं कपिलं वेदगर्भं मैत्रेय उवाच ईडितो भगवानेवं कपिलाख्यः परः पुमान् वाजा विक्लवयेत्याह मातरं मातृवत्सलः कपिल उवाच मार्गेणानेन मातस्ते सुसेव्यो नोदितेन मे आस्थितेन परां काष्ठाम् अचिरादवरोत्स्यसि श्रद्धस्त्वैतन्मदं मह्यं जुष्टं यद्ब्रह्मवादिभिः येन मामभवं याय मृत्युमृच्छन्त्य तद्विदः मैत्रेय उवाच इति प्रदर्श्य भगवान् सदीं तामात्मनो गतिं स्वमात्रा ब्रह्मवादिन्या कपिल अनुमतो ययौ सा चाभितनयोक्तेन योगादेशेन योगयुक् तस्मिन्नाश्रम आपीडे सरस्वत्या समाहिता अभीक्ष्णावगाह गप्पिशान् जडिलान् कुडिलाळगान् आत्मानं चोग्रतपसा बिभ्रतीचीर्णं कृशं प्रजापते कर्दमस्य तपो योग विजृम्भितं स्वगार्हस्थ्यमनौपम्यं पार्थ्यं वैमानिकैरपि पयस्फेनेनि भाषय्या दान्दारुग्मपरिच्छदाः आसनानि च हैमानि सुस्पर्शास्तरणानि च स्वष्टस्फिडकुडेषु महा मारदक्कतेषु च रत्नप्रदीपा आभान्ति ललनारत्नसंयुताः गृह्योद्यानं कुसुमितै रम्यं बह्वमरद्रुमैः कूजद्विहमिथुनं गायन्मत्तमधुव्रतं यत्र प्रविष्टमात्मानं विबुधानुचरा जगुः वाप्यामुल्पलगन्धिन्यां कर्धमेनोपलालितं हित्वा तदीप्सिततमं पाख्याखण्डलयोषितां किञ्चिच्चकारवदनं पुत्रविश्लेषणातुरां वनं प्रव्रजिते पत्या अवपत्य विहरारुहा ज्ञाज्ञतत्वाप्यभुन्नष्टे वत्से गौरिव वत्सलां तमेव ध्यायति देवम् अपत्यं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहा तादृशे गृहे ध्यायति भगवद्रूपं यदाहध्यानगोचरं सूतप्रसन्नवदनं समस्तव्यस्तचिन्तया भक्तिप्रवाहयोगेन वैरागेण बलीयसा युक्तानुष्ठानजातेन ज्ञानेन ब्रह्मकेतुना विशुद्धेन तद् आत्मानमात्मना विश्वतो मुखं
स्वानो द्यूत्यातिरो भूतम् आया गुणविशेषणं ब्रह्मण्यवस्थितम् अधिर्भगवत्यास्मः संश्रये निवृत्तजीवापत्तित्वात् क्षीणक्लेशाक्तनिर्वृतिः नित्यारूढसमाधित्वात् परावृत्तगुणभ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टविमोदितः तद्देहः परदपोषो अपकृशब्दाद्य सम्भवात् बभौ मलैरवच्छन्न सधूम इव पावकः स्वाङ्गं तपो योगमयं मुक्तकेशं गदाम्बरं दैवगुप्तं न बुबुधे वासुदेव प्रविष्टधीः एवं सा कपिलोक्तेन मार्गेणाचिरदः परम् आत्मानं ब्रह्म निर्वाणं भगवन्तमवापः तद्वीरासीत् पुण्यतमं क्षेत्रं त्रैलोक्यविश्रुतं नाम्ना सिद्धपदं यत्र सा संसिद्धिमुपेयुषी तस्यास्तद्योगविदुत्तम् आर्त्यं मर्त्य बभूस्तरीत् स्तोत्रसाम्प्रभरा सौम्य सिद्धिदा सिद्धसेविदा कपिलोऽपि महायोगी भगवान् पितुराश्रमात् मादरं समनुज्ञाप्य प्रागुद्दीचिं दिशं ययौ सिद्धचारण गन्धर्वै मुनिभिश्चाप्सरोगणैः स्तूयमानः समुद्रेण दत्तार्हणनिकेतनः आस्ते योगं समास्ताय साङ्ख्याचार्यैरभीष्टुतः त्रयाणामभिलोकानाम् उपशान्त्यै समाहितः एतन्निगदितं ताद यत्पृष्टोऽहं तवानघ कपिलस्य च संवादो देवहूत्याश्च पावनक य इदमनुशृणोति योऽभिधत्ते कपिलमुनेर्मदमात्मयोगगुह्यं भगवति कृदति सुपर्णकेदा उपलभेदे भगवत्पदारविन्दम् इति श्रीमद्भागवते महापुराणे वैयासिकाम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने त्रयस्त्रिंशत्तमोऽध्यायः समाप्तोऽयं तृतीयस्कन्धः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।